शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। ॐ सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ जले विष्णु स्थले विष्णुर्विष्णुः पर्वतमस्तके ज्वालामालाकुले विष्णु सर्वविष्णुमयं जगत्। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। ॐ मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरि मङ्गलं लक्ष्मणभ्राता मङ्गलं जानकीवरः मङ्गलं सुन्दररामो मङ्गलं सुन्दरो रामो मङ्गलं हनुमत्प्रिय मङ्गलं परमानन्दो मङ्गलं परमेश्वर मङ्गलं श्रीपद्मनाभो मङ्गलं पद्मलोचन मङ्गलं करुणासिन्धु मङ्गलं विश्वपालक मङ्गलं सच्चिदानन्दो मङ्गलजगदीश्वर मङ्गलं सच्चिदानन्दो मङ्गलं जगदीश्वर मङ्गलं श्रीरङ्गनाथो मङ्गलं पुरुषोत्तम मङ्गलं कमलाकान्तो मङ्गलं भक्तवत्सल मङ्गलं कमलानन्दो मङ्गलं कमलालय मङ्गलं भगवान् कृष्णो मङ्गलं विश्वजीवन मङ्गलं माधवो धीरो मङ्गलं धरणीधर मङ्गलं देवकी पुत्रो मङ्गलं पुष्टिवर्धनः मङ्गलं रघुनामानो मङ्गलं बन्धुबान्धवः मङ्गलं रुक्मिणीनाथो मङ्गलं शोभति प्रियः मङ्गलं गोकुलाधीशो मङ्गलं देवकीसुतः मङ्गलं लोकसारङ्गी मङ्गलं धर्मवर्धनः मङ्गलं सर्वशास्त्रज्ञो मङ्गलं साधुवल्लभः इदं स्तोत्रं महादिव्यं महामङ्गलकारकं व्यासेन कथितं पूर्वमहापातकनाशनं य पठेत् प्रातः उत्थाय सायंकाल नरोत्तमं कथनं परमैश्वर्यं लभते नात्र संशयः भवेद्वर्षशतायुश्च सर्वरोगविवर्जितः मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। ॐ विष्णवे नमः।